अभिवादे अहमस्मि नीतीश भारद्वाजः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ताप्रसारणे। सर्वादौ प्रमुखवार्ताः श्रूयन्ताम्। द्वितीयचरणाय निर्वाचनप्रचारं चरमस्थाने अस्ति। प्रधानमन्त्री नरेन्द्र मोदी अद्य उत्तरप्रदेशस्य अलीगढे निर्वाचनजनसभां कुर्यात्। गृहमन्त्री अमित शाहः छत्तीसगढस्य कांकेर इत्यत्र प्रस्तुयात् सबलं सामर्थ्यम्। लोकसभा निर्वाचनाय विपक्षस्य अपि जवीया गत्या प्रचारम्। कांग्रेस दलाध्यक्षः मल्लिकार्जुन खड़गेः अद्य कर्णाटके अथ च बसपा दलस्य प्रमुखा मायावती तेलंगानाराज्ये कुर्यात् निर्वाचनसभाम्। तृतीयचरणाय नामाङ्कन प्रत्यावर्तनस्य अद्य अन्तिमः दिवसः। अस्मिन् चरणे 11 राज्यानां 95 लोकसभासनेषु मई मासस्य 7 दिनाङ्के भवेत् मतदानम्। राष्ट्रपति पदासीना द्रौपदी मुर्मुः अद्य राष्ट्रपतिभवने प्रदद्यात् पद्मपुरस्काराः। पूर्वोपराष्ट्रपतिः एम वेंकैया नायडुः इत्यस्मै अथ च भरतनाट्यं नृत्यांगना डॉक्टर पद्मा सुब्रह्मण्यम इत्यस्यै प्रदीयते पद्मविभूषणपुरस्कारः। निदाघलहर्याः आशङ्कायाम् अल्पवृष्टेः अनन्तरं राजधान्यां दिल्ल्याम् अभवत् सुवातावरणं। तत्रैव देशस्य पूर्ववर्ती क्षेत्रेषु आगामि 5 दिवसेषु अत्युष्णतायाः संभावना। भारतस्य डी गुकेशः जितवान् शतरञ्जस्पर्धा। 17-वर्षीयः गुकेशः स्पर्धां जितवत्सु सर्वतः अल्पवयसः क्रीडकः। साम्प्रतं विजित विश्वमानाङ्केन डिङ्ग लिरेन् इत्येतेन सह स्पर्धिष्यति। अथ वार्ताः विस्तृतीकृताः। राष्ट्रपति पदासीना द्रौपदी मुर्मुः अद्य राष्ट्रपतिभवने पद्मपुरस्कारान् प्रदद्यात्। राष्ट्रपति पदासीना द्रौपदी मुर्मुः प्राक्तनः उपराष्ट्रपतये एम वेंकैया नायडू इत्येतस्मै अथ भरतनाट्यं नृत्यांगनायै डॉक्टर पद्मा सुब्रह्मण्यम इत्यस्यै च पद्मविभूषणपुरस्कारं प्रदद्यात्। डॉक्टर विन्देश्वर पाठक इत्यस्मै मरणात् परं पद्मविभूषणपुरस्कारः प्रदत्तं गतः स्यात्। अभिनेत्रे मिथुन चक्रवर्तिने गायिकायै उषा उत्थुप इत्येतस्यै च पद्मभूषणपुरस्कारः प्रदीयेत। एतत् समेत्य समाजसेविने डॉक्टर सीताराम जिन्दलाय, हृदयरोगविशेषज्ञाय डॉक्टर तेजस मधुसूदन पटेल इत्येतस्मै अथ च उत्तरप्रदेशस्य पूर्वराज्यपालाय राम नाईक इत्येतस्मै अपि पद्मभूषणपुरस्कारः प्रदास्यन्ते। लोकसभा निर्वाचनार्थं सर्वाणि दलानि सन्नद्धानि अलक्ष्यन्ते। भाजपा इत्येतद्दलीयः वरिष्ठः नेता प्रधानमन्त्री नरेन्द्र मोदी अद्य उत्तरप्रदेशस्य अलीगढे निर्वाचनप्रचारे रतः भवेत्। अलीगढे तावत् लोकसभा निर्वाचनस्य द्वितीयचरणे एतस्य मासस्य 26 दिनाङ्के मतदानं जायेत। जैनधर्मस्य 24तमस्य तीर्थङ्करस्य भगवतः महावीरस्य 50-पंचविंशतितम्याः जयन्त्याः अवसरे प्रधानमन्त्री नरेन्द्र मोदी निर्वाणमहोत्सवे भागं गृहीतवान्। कार्यक्रमः एषः प्रगतिमैदानस्थिते भारतमण्डपम् इत्यत्र आयोजितः आसीत्। प्रधानमन्त्री भगवतः महावीरस्य प्रतिमाम् उद्दिश्य पुष्पाणि अर्पितवान्। असौ जैन साधुजनान् सम्मिल्य अपि तेभ्यः आशीर्वादं गृहीतवान्। निर्वाणमहोत्सवस्य उद्घाटनक्रमे स्मारक चीटिकां पणकं च विशिष्टं लोकसमक्षं प्रवर्तितवान्। प्रधानमन्त्री भारतस्य अध्यात्मतत्त्वं देशस्य प्राणशक्तिः इत्येवं निरूपितवान्। असौ उक्तवान् यत् देशस्य स्वातन्त्र्यस्य 75 वर्षाणाम् अनन्तरं सर्वैः वादविवादात् निर्गतस्य अमृततत्त्वस्य अग्रे नयनाय प्रतिज्ञा कर्तव्या इति। वैश्विक संघर्षों के बीच देश युद्धरत हो रहे हैं। ऐसे में हमारे तीर्थंकरों की शिक्षाएं और भी महत्वपूर्ण हो गई है। उन्होंने
मानवता को वाद विवाद से बचाने के लिए अनेकांतवाद और शातवाद जैसे दर्शन दिए हैं। अनेकांतवाद यानी एक विषय के अनेक पहलुओं को समझना, दूसरों के दृष्टिकोण को भी देखने और स्वीकारने की उदारता वाला। आस्था की ऐसी मुक्त व्याख्या, यही तो भारत की विशेषता है और यही भारत का मानवता को संदेश है। साथियों, आज संघर्षों में फंसी दुनिया भारत से शांति की अपेक्षा कर रही है। नए भारत के इस नई भूमिका का श्रेय हमारे बढ़ते सामर्थ्य और विदेश नीति को दिया जा रहा है, लेकिन मैं आपको बताना चाहता हूं, इसमें हमारी सांस्कृतिक छवि का बहुत बड़ा योगदान है। उल्गुलान न्याय महाजनसभा रांची नगरे विपक्षी दलानां इंडी इत्यतया महासंयुत्य आयोजिता जाता। विपक्षी दलानां महासंयुत्या आयोजितायां जनसभायाम् एतस्याम् अनेके शीर्षस्तरीयाः नेतारः दृष्टिङ्गताः अभवन्। कांग्रेस दलाध्यक्षः मल्लिकार्जुन खड़गे इत्येतं समेत्य तेजस्वी यादवः, अखिलेश यादवः, दीपांकर भट्टाचार्यः, संजय सिंहः, अरविंद केजरीवालस्य पत्नी सुनीता केजरीवालः, नेशनल कॉन्फ्रेंस इत्येतस्य दलस्य फारूक अब्दुल्ला अथ अन्ये अनेके नेतारः अत्र भागं गृहीतवन्तः। परन्तु राहुल गान्धी अस्वस्थतायाः कारणात् एतस्यां जनसभायां न उपस्थितः जातः। इतः पूर्वं वामदलीयः नेता सीताराम येचुरी अपि केरलराज्ये निर्वाचनप्रचारव्यस्ततां स्वकीयां संसूच्य जनसभायाः एतस्याः स्वदौर्यमेव स्थापितवान्। तावत् जनसभाम् एतां सम्बोधयन्तः विपक्षीदलीयाः नेतारः उक्तवन्तः यत् एषा हि विशिष्टा जनसभा परिवर्तनपरं शङ्खनादं कुर्यात्। उल्गुलान जनसभायां भागग्रहणाय आगतयोः राजद कांग्रेस दलीय कार्यकर्तृवर्गयोः समूहद्वये तावत् संघर्षः अपि जातः। अत्र अवसरे परस्परम् आसन्दिकानामपि क्षेपः दृष्टिङ्गतः। वस्तुतः शीर्षस्तरीयाः परस्परविरुद्धाः अपि विपक्षीदलीयाः नेतारः केवलं मोदी विरोधार्थम् एकीकृताः सन्ति इति पुनरपि प्रकटितमभवत्। लोकसभासनार्थम् आलक्ष्य सर्वेषां दलानां प्रचारकार्यं तीव्रगत्या प्रचलति। एतस्मिन् क्रमे प्रधानमन्त्री नरेन्द्र मोदी ह्यः राजस्थानस्य जालोर नगरं सम्प्राप्य विशालजनसभायां भागं गृहीतवान्। सः तत्र जनान् अभिनन्दितवान्। एतस्मिन् च समये जनसभायां समागते विशालजनसमूहे महान् उत्साहः दृष्टिङ्गतः। विजयशङ्खनाद जनसभां सम्बोधयन् असौ पुनरपि राष्ट्रियजनतान्त्रिकसंयुतेः चतुश्शतासनाधिकानां विजयस्य उद्घोषं कृतवान्। असौ अवदत् यत् कांग्रेस दलेन अस्माकं मातरः भगिन्यः च शौचालयः वातीन्धन विद्युज्जलादि सौविध्येभ्यः वस्तुतः अपेक्षया दूरीकृताः आसन्। देश को 2014 के पहले जो हालात थे, वो हालात वापस नहीं चाहिए। हर कोई कांग्रेस की कमजोर सरकार को आते जाने वाले लोग भी धमकाते थे और हर कोई देश को लूटने में जुटा था। प्रधानमंत्री को तो कोई पूछता ही नहीं था। सरकार रिमोट कंट्रोल से चला करती थी। भारतीय जनता पार्टी इत्येतस्य दलस्य राष्ट्रीय अध्यक्षः जेपी नड्डा इत्यसौ ह्यः महाराष्ट्र कर्नाटक राज्ययोः प्रवासे आसीत्। महाराष्ट्रस्य बुलढाणा जनपदे निर्वाचनसभां सम्बोधयन् जेपी नड्डा इत्यसौ अवदत् यत् जनतया देशार्थं स्थिरं प्रशासनं प्रकल्पितं, यस्य फलस्वरूपं वयम् अनेकदेशेभ्यः धार्मिकोत्पीडनकारणात् भारतं प्रति आगतेभ्यः शरणार्थीजनेभ्यः नागरिकता प्रदानार्थं नागरिकता संशोधन विधेयकम् उपकल्पितवन्तः इति। तेन ह्यः उक्तं यत् आगामि 23 वर्षेषु भारतं विकसितं राष्ट्रं भवेत्। जेपी नड्डा इत्यसौ पुनरपि उक्तवान् यत् प्रधानमन्त्रिणः मोदिनः केन्द्रे समागमनानन्तरं सत्यमेव बहु परिवर्तनं जातमस्ति इति।
केन्द्रीय मंत्री अथ भाजपा इत्येतस्य दलस्य वरिष्ठनेता अनुराग सिंह ठाकुरः च इण्डी इत्याख्यायां महासंयुत्यां पुनरपि वाक्प्रहरणं कृतवान्। उक्तवान् च यत् एतस्मिन् निर्वाचनक्रमे पुनरपि भ्रष्टाचारिभिः संघटिता संयुतिः स्वतः स्वच्छा भवेदिति। इस बार फिर इन भ्रष्टाचारियों के गठबंधन की सफाई होगी। लोगों ने मन पक्का बना लिया है। और राहुल जी को मैं इतना कहना चाहता हूं, ना 2014 में ना 2019 में आपको जनता ने जिताया। इस बार भी कांग्रेस की लड़ाई केवल 40 पार करने की है और भाजपा को जनता पूर्ण बहुमत और 400 पार करने का आशीर्वाद देगी। केन्द्रीय मंत्री अमित शाह बिहार राज्यस्य कटिहारे जनसभां सम्बोधितवान्। सः कटिहारतः भाजपादलस्य प्रत्याशिनः जयाय जनान् आहूतवान्। तेन उक्तं यत् देशात् प्रधानमन्त्रिणा मोदिना परिवारवादः जातिवादश्च अपसारितः। बसपादलस्य प्रमुखा मायावती ह्यः उत्तरप्रदेशस्य अमरोहानगरे जनसभां सम्बोधितवती। भाजपादलं कांग्रेसदलं च आलोचयन्ती मायावती उक्तवती यत् वर्तमाने भाजपा प्रशासनेन कृषकेषु विशेषध्यानं न दत्तमिति। दिल्लीस्थिते कांग्रेस मुख्यालये गतदिवसे दलस्य केन्द्रीय निर्वाचनसमित्युपवेशनम् अभवत्। अस्मिन् उपवेशने कांग्रेसदलाध्यक्षः मल्लिकार्जुन खड़गेः, कांग्रेसनेत्री सोनिया गान्धिः अथ च पञ्जाबस्य वरिष्ठनेतारः अपि उपस्थिताः आसन्। उपवेशनस्य विषयः बिहार पंजाब हरियाणा राज्यानां लोकसभासनेभ्यः प्रत्याशिनां चर्चा इति आसीत्। कांग्रेसदलस्य केन्द्रीय निर्वाचनसमित्युपवेशनं शनिवासरे अपि जातम् आसीत्। केरलस्य वायनाड इत्यत्र कांग्रेसदलस्य जनपद कांग्रेस समितेः महासचिवः PM सुधाकरन् इत्यसौ कांग्रेसदलात् त्यागपत्रं समर्प्य भारतीय जनता पार्टी इति दले सम्मिलितः अभवत्। भाजपादले सम्मिल्य सुधाकरन् उक्तवान् यत् वर्तमानसमये सांसदः अथ च वायनाड लोकसभासने कांग्रेस प्रत्याशी राहुलः गान्धी दलस्य जनपदनेतृभ्यः अप्राप्यः आसीत्। सुधाकरन् उक्तवान् यत् मया सह मेलने समर्थः नास्ति चेत् सामान्यजनस्य स्थितेः कल्पनां करोतु। तस्मै 5 वर्षाणि दत्तानि आसन्। यदि वयम् एकम् इतोपि कार्यकालं दद्मः चेत् एषः वायनाडस्य विकाससम्भावनाः नाशयिष्यति। प्रधानमन्त्रिणा मोदिना एकस्मिन् साक्षात्कारे उक्तवान् यत् राहुलः गान्धिः एप्रिल् मासस्य 26 दिनाङ्कात् परम् अन्यक्षेत्रादपि नामाङ्कनं करिष्यति। अधुना सः अमेठीम् इव वायनाडक्षेत्रमपि त्यक्त्वा पलायनं करिष्यति। राजस्थानस्य झालावाड़ जनपदे एकस्यां भीषणमार्गदुर्घटनायां 9 जनाः कालकवलिताः अभवन्। झालावाड़ जनपदस्य अकलेरा क्षेत्रे विवाहसमारोहस्य यात्रिणां कार्यानस्य ट्रक्यानेन सह संघटनेन दुर्घटना अभवत्। उभयोः वाहनयोः तत्र संघट्टः अभवत्। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।